वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं। ನಮಃ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ತಿರುಚಾನೂರಿನಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ಪುಣ್ಯಪ್ರದವಾದ ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ ಸುಸ್ವಾಗತ. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಬಂದ ಭಕ್ತರಿಂದ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಆರಂಭ ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯನ್ನು ಮಾಡುತ್ತಾ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕವರೇಣ್ಯರು ಆರಂಭಿಸಿದ್ದಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಜಗದೊಡೆಯನ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಈ ಸನ್ನಿಧಾನ, ಆ ಭಗವಂತನಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯಳಾಗಿರ್ತಕ್ಕಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರು ಸಿಂಹಾಸನದಲ್ಲಿ ವಿರಾಜಿಸ್ತಾ ಇದ್ದಾರೆ. ಇವರೀರ್ವರಿಗೂ ಕೂಡ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪಾಂಚರಾತ್ರ ಆಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ನೆರವೇರಿಸಿಕೊಡಲಾಗ್ತಾ ಇದೆ. ಅರ್ಚಕ ವರೇಣ್ಯರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅಥವಾ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ತದಂಗವಾಗಿ ಕಲಶದ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿಯನ್ನಿರಿಸಿ ಪುಷ್ಪ ಮಾಲೆಗಳಿಂದ ಅಲಂಕಾರವನ್ನು ಮಾಡಿರುವಂತಹದ್ದು, ಗಂಧ ಪುಷ್ಪಾದಿ ಅಕ್ಷತೆಗಳನ್ನು ಕೂಡ ಸಮರ್ಪಣೆ ಮಾಡ್ತಾ ಕಲಶಸ್ಯ ಮುಖೆ ವಿಷ್ಣು ಕಂಠೆ ರುದ್ರ ಸಮಾಶ್ರಿತಃ ಮೂಲೆ ತತ್ರ ಸ್ಥಿತೋ ಬ್ರಹ್ಮ ಮಧ್ಯೆ ಮಾತೃಗಣಾ ಸ್ಮೃತಃ ಎಂಬುದಾಗಿ ಎಲ್ಲ ದೇವತೆಗಳ ದಿವ್ಯವಾದ ನದಿಗಳ ಸನ್ನಿಧಾನವನ್ನು ಇಲ್ಲಿ ಪ್ರಾರ್ಥಿಸಿ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇರುವಂತಹದ್ದು. ಇದಾದ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣಧಾರಣೆ, ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟಿ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ಅದಾದ ನಂತರ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವಿರುತ್ತದೆ. ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ನಮಃ प्राणेन शिरोमयो भोः या वा पृथिवी प्रकसापयोभिः गोदावरी यज्ञे मा पुनीता जगद्भिः परिष्ठैर्देवमन्वभिः दक्षैः पुनाहिमा तेन देवा अपुनता दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे पावमानिरध्येति संभृतकमरसार्हकं सपोतमस्नाति मातरिस्वना पावमानीर्य अध्येति संभृतकमरसां तस्मै सरस्वती दुहे पावमाने स्वस्त्ययने प्रकस्वती संभर्तो रसः ब्राह्मणेष्वप्रतगोहिता पावमानेर्दिशन्तु नः मान् समर्थयन्तु नः देवैः समाभृताः पावमाने स्वस्त्ययने घृतश्च्युतः संभर्तो रसः ब्राह्मणेष्वप्रतगोहिता येन देवा पवित्रेण आत्मानं पुनदे सदा येन सहस्रधारेण पावमान्यपुनन्तु माजापत्यं पवित्रं तदोद्यामकं हिरण्मयं येन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीति सह मा पुनातो सोमस्वस्त्या वरुणः समीच्या नमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवस्सुवः संयोरावृणीमहे दातुं यज्ञाय दातुं यज्ञपतके दैवी स्वस्तिरस्तु नः मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं तन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः।
अन्तः वै देवाः यज्ञाय अपुनोदते एवा भवन् यः एवं विद्वान् यज्ञाय पुनीते भवति एवा वै भवयित्वा अन्तः प्रेति पादयति मनुष्यलोक इति मनुष्यलोके एवा येनम् पवयित्वा भूतं देवलोकमिति देवलोकं प्रेति नयति अदीक्षितः एकया आहुत्येत्याहुत्याः इति आहो ध्रुवेण सह जुहोति दीक्षितत्वायेति दीक्षितत्वाय शुचा पञ्चमी पञ्चाक्षरेति पञ्चाक्षराः पङ्क्तिः पाङ्क्तः यज्ञम् एवावेति रुन्धे आकोत्याकोत्यै प्रयुजयति प्रायुजे अग्नये स्वाहा इति आकोत्येत्याकोत्याः हि पुरुषः यज्ञाभिः प्रयुङ्क्त इति प्रान्ते यजेजा इति मेधायै मनसे अग्नये स्वाहा इति मेधया हि मनसा पुरुषः यज्ञम् अभिगच्छतीत्यभिगच्छति सरस्वत्यै पूष्णे अग्नये स्वाहा इति वाग् वै सरस्वती पृथिवी पूषा वाचा एव पृथिव्या यज्ञम् प्रेति युङ्गे आपः देवीः बृहदेः विश्वसम्भव इति विश्वसम्भवः इति आहायाः वै वर्ष्याः ताः आपः देवीः बृहदेः विश्वसम्भव इति विश्वसम्भवः यत् एतत् जुहोना ब्रूयात् दिव्याः आपः अशान्ताः इमं लोकम् येति गच्छेयुः आपः देवीः बृहदेः विश्वसम्भव इति विश्वसम्भवः इति आहास्मै एवायेनाः लोकाय शान्ताः इमं लोकं येति गच्छन्ति द्यावा पृथिवी इति द्यावा पृथिवी इति आहा द्यावा पृथिव्यारिति द्यावा पृथिव्याः हि यज्ञः पुरो अन्तरिक्षम् इति आहा अन्तरिक्षे हि यज्ञः बृहस्पतिः नः हविषा धातु इति आहा ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एवास्मै यज्ञम् अवेति रुन्धेः यत् ब्रूयात् विधेः इति यज्ञस्थानमिति यज्ञस्थानं पृच्छेते वृधातु इति आहा यज्ञस्थानमिति स्थानम् केवापरीति वृणक्ति प्रजापतिरिति प्रजापतिः यज्ञम् अयजता सः अस्माते सृष्टः पराङ् ऐते सः प्रेति यजोः अम्लीनात् प्रेति सा मातां ऋग उदिति अयच्छत् यत् ऋग उदयच्छदित्युत् अयच्छत् तत् औद्ग्रहणस्य औग्रहणत्वमित्योद्ग्रहणत्वं प्रजायोति यज्ञस्य उद्यत्य इत्युतो यत्ते अनष्टविद्यनो उदिति अयच्छते इति आहो तस्मात् अनुष्टभेत्यनोद्भायोति यज्ञस्य इत्युत यत्ति द्वादशा वात्सबन्धानीति वात्सबन्धानि उदिति अयच्छन् इति आहो तस्मात् द्वादशभिरिति द्वादशाभिः वात्सबन्धविद इति वात्सबन्धविदः दीक्षयन्ति सा वै एषा अनुष्टगिच्चनोस्तके वागे अनुष्टगिच्चनोस्तके यते यतया दीक्षगति भाषा एवायनं सर्वया दीक्षयति विश्वे देवस्य नेतो इति आहावित्री एतेन वर्तः वृणीता सख्यम् इति आहाविदेवत्येति पितृदेवत्या एतेन विश्वे राजः युध्यति इति वैश्वदेवीति वैश्वादेवी एतेन जुम्नं प्रणीता पुष्यते इति पौष्णी एतेन सा वै एषा सर्वदेवत्येति सर्वदेवत्या आयते एतया ऋचा दीक्षयति सर्वाभिः एवायनं
देवताभिः दीक्षयति सप्ताक्षरमिति सप्ताक्षरम् प्रथमं पदम् अष्टाक्षराणीत्यष्टा अक्षराणि त्रीणि यानि त्रीणि तानि अष्टौ यद्वेदीयन्ति यानि चत्वारि तानि अष्टौ यदे अष्टाक्षरेत्यष्टा अक्षराः तेन गायत्री यदे एकादशाक्षरेत्येकादश अक्षराः तेन दृष्टके यदे द्वादशाक्षरेति द्वादश अक्षराः तेन जगति सा वै एषा ऋक् सर्वाणि छन्दागुंसीयते एतया ऋचा दीक्षयति सर्वेभिः एव छन्दोभिः छन्दाभिः दीक्षयति सप्ताक्षरमिति सप्ताक्षरम् प्रथमं पदं सप्तपदेति सप्तपदाः चत्वरि पशवः चत्वरि पशूनेव वेति एकस्मात् अक्षरात् अनात्तं प्रथमं पदं तस्मात् वाचः अनात्तं तत् मनुष्याः वेति जीवन्ति पूर्णया ज्योति पूर्णः इव हि प्रजापतिरिति प्रजापतेरिति प्रजापतेः आप्तेन्यो नयेतिनि वो नयाः ज्योतिर्यो नादितिनि वो नाद हे प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः असृजता प्रजानामिति प्रजानाः सृष्ट्यै ऋक्षामे सामे वै देवेभ्यः यज्ञाय अधिष्ठवाने इति रूपं कृत्वा अवक्रम्येत्यपक्रम्य अधिष्ठतां ते अमन्यन्तायं वै इमे इति उपावत्स्यत इत्युपावत्स्यता सा इदं भविष्यति इति ते इति उपेति अमन्त्रयन्ता ते इति अहोरात्रयोरित्यः महिमानम् अवनिधायेत्यपनिधाय देवान् उपावर्तेतामित्युपावर्तेताम् एषः वै ऋचा वर्णः यते शुक्लम् कृष्णाजिनस्येति कृष्णाजिनस्य एषः साम्नः यते कृष्णं ऋक्षामयोः शिल्पे इति सः इति आहारिक्षामे इत्यक्षामे एव अवेति रुन्धे एषः वै अन्नः वर्णः यते शुक्लं कृष्णाजिनस्येति कृष्णाजिनस्य एषः रात्र्याः यते कृष्णं यत् एव येनयोः तत्रान्यक्तमिति अक्तं तदे एव अवेति रुन्धे कृष्णाजिनेनेति कृष्णाजिनेन दीक्षयति ब्रह्मणः वै एतते रूपं यते कृष्णाजिनमिति कृष्णाजिनं ब्रह्मणा एव येन दीक्षयति मां ध्येयं शिक्षमानस्य देव इति आह यथा यजुरिति यथा गजुः एव एतते गर्भः वै एषः यते दीक्षितः वल्पं वासः प्रेति ओनुतेः तस्मात् गर्भाः प्रावृताः जायन्ते सोमस्य क्रयात् अपेति ओन्वेदायते पुरा सोमस्य अपोन्वेदेत्यप ओन्वेद गर्भाः प्रजानामिति प्राजानां परापादुका इति परापादुकाः दुर्वेदे सोमे अपेति ओन्वेदेः जायते एव तत् अधो इति यथा वशीयागुंसम् प्रत्यपोर्णत इति प्रति अपोर्णते तादृश एव तद् अङ्गिरसः लोकं यन्तः ऊर्जं वेति अवजन्त ततः यत् अत्यशिष्यतेत्यति अधिष्यता ते सराः भवन् ऊर्क वै सराः यत् शरमयीति शरामयी मेखला भवति ऊर्जं एव वेति रुन्धे मध्यतः समिति नक्ष्यति मध्यतः एव अस्मै ऊर्जं दधाति तस्माद् मध्यतः ऊर्जा भुञ्जते ऊर्ध्वं वै पुरुषस्य नाभ्यै मेध्यम् अवाचीनम् अवेद्यं यद् मध्यतः सन्नक्ष्यति सम्नक्ष्यति मेध्यं च एव अस्या मे
मेध्यं चाव्यावर्तयति दिवि आवर्तयति इन्द्रः वृत्राय वज्रं प्रेति अहरते सः त्रेधा वीति अभवते स्याः तृतीयां प्रदाः तृतीयां योपः तृतीयां ये अन्तःसरा इत्यन्तः सराः अशीर्यन्त ते सराः अभवन्नेतते सराणां सरत्वमिति सरात्वं वज्रः वै सराः क्षुते खलु वै मनुष्यस्य भ्रातृव्यः यते सरमयीति सरामयी मेखला भवति वज्रेण एव साक्षादिति साक्षात् क्षुधं भ्रातृव्यः मध्यतः अपेति हते त्रिवृति त्रेवते भवति त्रिवृति त्रेवते वै प्राण इति प्राणः त्रिवृतमिति त्रेवतम् एव प्राणमिति प्राणं मध्यता यजमाने पृथ्वी भवति रज्जूनां व्यावृत्या इति आवृत्यै मेखलया यजमानं दीक्षयति योक्तेन पत्नीं मिथुनत्वायेति मिथुनात्वायज्ञः दक्षिणाभीति अध्यागते तां समिति अभवते तते इन्द्रः अजायते सामन्यताया वै मत इतः अपरः जिरेच्यते सः इदं भविष्यति इति तां प्रेति अविशते तस्याः इन्द्रः एव अजागता सः मन्यता यः वै मद इतः मद इतः वै इतः जनिष्यते सः इदं भविष्यति इति तां प्रेति अविशते तस्याः इन्द्रः एव अजायत सः अमन्यत यः वै मद इतः अपरः सः इदं भविष्यति इति तस्याः अनुमृष्येत्यनुमृष्य योनिं येते अच्छिनते सा सूतवसेति सूतवसा अभवते तते सूतवसाया इति सूतवसायै जन्म कृष्णाविषाणां प्रेति यच्छति स योनिमिति सा योनिं येव यज्ञं करोति स योनिमिति सा योनिं दक्षिणां स योनिमिति सा योनिम् इन्द्रं स योनित्वायेति स योनित्वाय कृष्यैत्वा सुदस्याया इति सुदस्यायै इति आह तस्मात् अकृष्टवच्या इत्यकृष्टवच्याः ओषधयः वच्यन्ते सुविप्पलाभ्य इति सुविप्पलाभ्यः त्वा ओषधीभ्य इत्यौषधीभ्यः इति आह तस्मात् ओषधयः फलं गृह्णन्ति यत् हस्तेन कण्डूयेत पावनं भावुका इति पावनं भावुकाः प्रजा इति प्रजाः स्युः यत् स्मयेत नग्नं भावुका इति नग्नं भावुकाः कृष्णविषाणयेति कृष्णाविषाणयाः कण्डूयते अभिगृह्येत्यभिगृह्य स्मयते प्रजानामिति प्रजानां गोपीथाय न पुरा दक्षिणाभ्यः नेतोः कृष्णविषाणामिति कृष्णाविषाणाम् अवेति च्युतेते यते पुरा दक्षिणाभ्यः नेतोः कृष्णविषाणामिति कृष्णाविषाणाम् अवच्युतेदित्यवच्युतेते योनिः प्रजानामिति
इति प्राजानां परा पादुकेति परा पादुका स्यात् नीतासु दक्षिणासु चात्वाले कृष्णविषाणामिति कृष्णाविषाणां प्रेति अस्यति योनिः वै यज्ञस्य चात्वालं योनिः कृष्णविषाणेति कृष्णः विषाणा योनो एव योनिं दधाति यज्ञस्य स योनित्वायेति स योनित्वाय वाके वै देवेभ्यः अपेति अक्रामते यज्ञाय अधिष्ठमाना सा वनस्पतीने प्रेति अविशते सा एषा वाके वनस्पतिषु वदति या दुन्दुभौ या तूणवे या वीणायां यते दीक्षितदण्डमिति दीक्षितदण्डम् प्रयच्छतीति प्रायच्छति वाचम् एव अवेति रन्धे औदुम्बरः भवति ऊर्क वै उदुम्बरः ऊर्जम् एव अवेति रुन्धे मुखेन संमितैति संमितः भवति मुखतः एव अस्मै ऊर्जम् दधाति तस्मात् मुखतः ऊर्जा भुञ्जते कृते सोमे मैत्रा वरुणायेति मैत्रा वरुणाय दण्डं प्रेति यच्छति मैत्रा वरुण इति मैत्रा वरुणः हि पुरस्तात् ऋत्विग्भ्यैत्यृत्विके वाचं विभजतीति विभजति तां ऋत्विजः यजमाने प्रदीति स्थापयन्ति स्वाहा यज्ञं मनसा इति आह मनसा हि पुरुषः यज्ञम् अभिगच्छतीत्यभिगच्छति स्वाहा या वा पृथिवीभ्यामिति या वा पृथिवीभ्याम् इति आह या वा पृथिव्यारिति या वा पृथिव्योः हि यज्ञः स्वाहा गुरु अन्तरिक्षात् इति आह अन्तरिक्षे हि यज्ञः स्वाहा यज्ञं वातादेयेति इति आह अयं वावायाः भवते तम् एव साक्षादिति साक्षात् येति रभते मुष्टीति करोति वाचं यच्छति यज्ञस्य शिष्टा अयं ब्राह्मणः इति आह त्रिः उपागस्वित्युपागंसो आह त्रिः उच्चैः उभयेभ्यः एवायनम् देव मनुष्येभ्य इति देव मनुष्येभ्यः प्रेति आह न पुरा नक्षत्रेभ्यः वाचं वीति यत् पुरा नक्षत्रेभ्यः वाचं विसृजेदिति विसृजेत् यज्ञं वीति छिञ्जात् उदितेष्वित्युत नक्षत्रेषु व्रतं वृणुत इति वाचं वीति सृजति यज्ञव्रत इति यज्ञः वै दीक्षितः यज्ञं एव अभीति वाचं वीति सृजति यदि विसृजेदिति विसृजेत् वैष्णवीं अन्विति ब्रूयात् यज्ञः वै विष्णुः यज्ञेन यज्ञं समिति तनोति दैवीं धियं मनामहे इति आह यज्ञम् एव तत् मृदयति सुपारेति सुपारा नः असत् वसे इति आह एव अवेति रुन्धे ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति होतव्यं दीक्षितस्य गृहा न होतव्या इति हविः वै दीक्षितः यत् जुहुजात् यजमानस्य अवधायेत्यवधाय जुहुजात् यत् न जुहुजात् यज्ञपरुरिति यज्ञपरुः अन्तः यात् ये देवाः मनो जाता इति मनः जाताः मनो युज इति मनः इति आह प्राणा इति प्राणाः वै देवाः मनो जाता इति मनः जाताः मनो युज इति मनः युजः तेषु एव परोक्षमिति परः अक्षं जुहोति तत् न इव हुतं न इव अहुतं स्वपन्तं वै दीक्षितं रक्षागुंसि जिघागुंसन्ति अग्निः खलु वै क्षोहेति रक्षः अग्ने त्वं स्विति जागृहि वयं स्विति मन्दिषीमहि इति आह अग्निम् एव अधिपामित्यधीपां कृत्वा स्वमिति रक्षसा अपहत्या इत्यपहत्यै अव्रत्यां
इव वै एषः करोति यः दीक्षितः स्वपिति त्वम् अग्ने व्रतपा इति व्रतपाः असि इति आह अग्निः वै देवानां व्रतपतिरिति व्रतपतिः सः एवायनं व्रतम् येति लम्भयति देवः येति मर्त्येषु येति इति आह देवः हि एषः सन् मर्त्येषु त्वां यज्ञेषु ईड्यः इति आह एतं हि यज्ञेषु ईडते अवेति वै दीक्षिता ते सुषुप्तः इन्द्रियां देवताः क्रामन्ति विश्वे देवाः अभीति माम् एति अववृत्रन्ने इति आह इन्द्रियेण एवायेनम् देवताभिः समिति नयति यत् एतत् जुहोन ब्रूयात् यावतः एव पशून् अभीति तावन्तः अस्य पशवः जुहोरास्व यत् सोमा इति भूयः भरा इति आह अपरिमितानित्यपरिमितानि एव अवेति रुन्धे चन्द्रम् असि मम भोगाय भव इति आह देवताम् एवायनाः परीति गृह्णाति वायवे त्वा वरुणाय त्वाः इति अनुदिशेदित्यनुदिशेत् यथा देवतमित्य यथा देवतं दक्षिणाः गमयेत् येति देवताभ्यः वृश्चेत एवं एताः अनुदिशतीत्यनुदिशति कथा देवतमिति कथा देवतौ एव दक्षिणाः गमयति न देवताभ्यः येति वृश्यते देवीः आपः अपां नपात् इति आह यत् वहामेध्यं यज्ञं सदेवमिति स देवं तत् वहामा अवेति क्रमेशम् अच्छिन्नं दन्तं पृथिव्यामिति केशम् इति आह सेतुं एव कृत्वा अदिति एति देवाः वै देवयजनमिति देवायजनम् अध्यवसायेत्यधि अवसाय दिशः न प्रेति अजान ते अन्याम् उपेति अधावन् त्वया प्रेति जानाम ते आदित्यां समिति अध्रियन्त त्वया प्रेति जानाम इति सा अब्रवीत् वरं वृणये मत्प्रायणा एव वहायज्ञा मदुदयना इति मद उदयनाः असन्ने इति तस्मात् रायणीय इति रायणीयः आदित्यः उदयनीय इत्यत् अयनीयः पञ्चदेवताः यजति पञ्चदिशाः इति प्राज्ञातिः अथो इति पञ्चाक्षरेति पञ्चाक्षराः भवन्ति पाङ्गाः यज्ञः यज्ञम् एव अवेति रुन्धे बध्यां स्वस्तिम् अयजन्ने प्राचीम् एव तया आदिसंव्रेति अजानन्ने अग्निनाः सोमेन प्रतीचीं सवित्रा उदीचीम् अदित्या ऊर्ध्वां बध्यां स्वस्तिम् यजति प्राचीम् एव तया आदिसंव्रेति जानाति वत्सा स्वस्तिम् इष्ट्वा अग्नि सोमामित्यग्नि सोमो यजति चक्षुषी इति वै यते यदे अग्नि सोमावित्यग्नि सोमो ताभ्याम् एव अन्विति पश्यति रोचमानः शोभनः शोभमानः कल्याणः
అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి అందములాయను అదననివి కలువల శేషలు కలికి నీ కొను సొలవక చూచేటి చూపులివి కలువల శేషలు కలికి నీ కొను సొలవక చూచేటి చూపులివి సొలవక చూచేటి చూపులివి చిలుకుల మొల్లల శేషలు మీలో చిలుకుల మొల్లల శేషలు మీలో నలుగడ ముసి ముసి నవ్వులివి నలుగడ ముసి ముసి నవ్వులివి నలుగడ ముసి ముసి నవ్వులివి కందువ మీనిచ్చ కళ్యాణమునకు అందములాయను అదననివి అందములాయను అదననివి
अग्निशोमावित्यग्नि सोमौः इष्ट्वा सवितारं यजति सवित्रप्रसूत इति सवित्रे प्रसूतः एव अन्विति पश्यति सवितारं इष्ट्वा अदितिं यजति यं वै अदितिः अस्याम् एव प्रतिष्ठायेति प्रतिष्ठाय अन्विति पश्यति अदितिम् इष्ट्वा मारुतिं ऋचम् अन्विति आह मरुतः वै देवानां विशः देवविषमिति देवाविषं खलु वै कल्पमानं मनुष्यविषमिति मनुष्यविषम् अन्विति कल्पते गते मारुतिं ऋजम् अन्वाहेत्यनु आह विषां क्लृप्त्यै ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति प्रयाजवदिति प्रयाजवते अननो याजमित्यननो याजम् प्रायणीयमिति प्रायणीयं कार्यम् अनुयाजवदित्यनु याजवते अप्रयाजमित्यप्रायाजम् उदगनीयमित्युत अयनीयम् इति इमे वै प्रयाजा इति प्रायाजाः अमीति अनुयाजा इत्यनुयाजाः सा एव सा यज्ञस्य सन्ततिरिति सन्ततिः तत् तथा कार्यम् आत्मा वै प्रयाजा इति प्रायाजाः प्रजेति प्राजा अनुयाजा इत्यनुयाजाः सा एव सा यज्ञस्य सन्ततिरिति सन्ततिः तत् तथा कार्यम् आत्मा वै प्रयाजा इति प्रायाजा प्रजेति प्राजा अनुयाजा इत्यनुयाजाः यत् प्रयाजानिति प्रायाजान् अन्तर्यादित्यन्तः यात् आत्मानम् अन्तः यात् यत् अनुयाजान् इत्यनुयाजान् अन्तर्यादित्यन्तः यात् प्रजामिति प्राजाम् अन्तः यात् यतः खलु वै यज्ञस्य विततस्येति विततस्य न क्रियते तद् अन्विति यज्ञः परेति भवति यज्ञं परा भवन्तमिति परा भवन्तं यजमानः अन्वित यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणिरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा జల నిధిలోని
పసనైన మీగడ పాల జల నిధిలోని పసనైన మీగడ పాల జల నిధిలోని పసనైన మీగడ మేలిమి తామెరలోని మిన్సువాసన పాల జల నిధిలోని పసనైన
ॐ